ॐ ह्रीं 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 श्रीं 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 ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपाये नवकोटिमूर्तये दुर्गादेव्यै नमः। ॐ ह्रीं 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 दुर्गार्तिनाशिनी सन्तानसौख्यं देहि देहि बन्धत्वं मृतवत्सत्त्वं च हर हर गर्भरक्षां गुरु गुरु सकलबाधां कुलजां बाह्यजां कृतमकृतां च नाशय नाशय सर्वगात्राणि रक्ष रक्ष गर्भं पोषय पोषय सर्वोपद्रवं शोषय शोषय स्वाहा। नमो देव्ये महादेव्ये शिवाय सततं नमः। नमः प्रकृते भद्राय नियता प्रणता स्मदां भगवन् देवदेव शकृपया त्वं जगत्प्रभो वश्चाख्यं कवचं ब्रूहि मह्यं शिष्यानते नघा यस्य प्रभावात् देवेश वंशवृद्धिर्हि जायते। सूर्य उवाच शृणु पुत्र प्रवक्ष्यामि वक्षाख्यं कवचं शुभं सन्तनावृद्धिपर्षणात् गर्भरक्षा सदा नृणां वन्ध्यापि लभते पुत्रं काकवन्ध्या सुतैर्यता मृता वत्सा सुपुत्रा स्यात् गर्भस्थिरप्रजायते अपुष्पा पुष्पिणी यस्य धारणाश्च सुखप्रसुः कन्यापुत्रारपुत्रेणी स्यास्यदेयस्तोत्रप्रभावतः भूतप्रेतजा बाधा या बाधा कुलदैज्यजा गृहबाधा देवबाधा बाधा शत्रुकृता च या भस्मीभवन्ति सर्यास्ता कवचस्य प्रभावतः सर्वरोगा विनश्यन्ति गर्भबालग्रहाश्च ये। ॐ पूर्वं रक्षतु वाराहि अग्नेयामम्बिका स्वयं दक्षिणे चण्डिका रक्षेत् नैऋत्यां शववाहिनी वाराहि पश्चिमे रक्षेत् वायव्यां च महेश्वरी उत्तरे वैष्णवी रक्षेत् ईशाने सिंहवाहिनी ऊर्ध्वां च शारदा रक्षेत् दधो रक्षतु पार्वती शाकम्भरी शिरो रक्षेत् मुखं रक्षतु भैरवी कण्ठं रक्षतु चामुण्डा हृदयं रक्षात् ततः शिवा ईशानी च भुजो रक्षेत् कुक्षो नाभिं च कालिका अपर्णा ह्यः पुत्रं रक्षेत् कटिं बस्ति शिवप्रिया उरु रक्षतु कौमारी जया जानुद्वयं तथा गुल्फो पादो सदा रक्षेत् ब्रह्माणि परमेश्वरी सर्वाङ्गानि रक्षेत् दुर्गा दुर्गा दुर्गार्तिनाशिनी। नमो देव्ये महादेव्ये दुर्गायै सततं नमः। पुत्रसौख्यं देहि देहि गर्भरक्षां कुरुष्व नः। ॐ ह्रीं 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 श्रीं श्रीं ह्रीं ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपायै नवकोटिमूर्तये दुर्गादेव्यै नमः। ह्रीं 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 दुर्गार्तिनाशिनी सन्तानसौख्यं देहि देहि बन्धत्वं मृतवत्सत्वं च हर हर गर्भरक्षां गुरु गुरु सकलबाधां कुलजां बाध्यजां कृतवकृतां च नाशय नाशय गर्भगात्राणि रक्ष रक्ष गर्भं पोषय पोषय गर्भोपद्रवं शोषय शोषय स्वाहा। अनेन कवचनाङ्गं सप्तवाराभिमन्त्रितं ऋतुस्नानजलं पीत्वा भवेद्गर्भवती ध्रुवं गर्भपातभये पीत्वा दृढगर्भा प्रजायते। अनेन कवचेनाथ मर्जिजाता निमेषमा सर्वबाधा विनिर्मुक्तो गर्भिणी स्यान्नम संशयः। अनेन कवचेन्नेह ग्रन्थितं रक्तदोरकं कटिदेशे धारयन्ति सुपुत्र सुखभागिनी असूतपुत्रमिन्द्राणां जयन्तं प्रभावतः गुरुपदिष्टवंशाख्यं कवचं तदिदं सुखे गुह्याद्गुह्यतरं चेदं न प्राकशं हि सर्वतः। धारणात् पठयेदस्य वंशच्छेदो न जायते बाला विनश्यन्ति पश्यन्ति गर्भस्तात्रा बला क्रतश्च जाश्च वन्ध्याः बलागृहीर्भूतगणेश्च रोगैर्न यत्र धर्माचरणं गृहे स्यात् धर्माचरणं गृहे स्यात्। ॐ नमः इति। ॐ ह्रीं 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 श्रीं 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 ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपाये नवकोटिमूर्तये दुर्गादेव्यै नमः। ॐ ह्रीं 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 दुर्गार्तिनाशिनी। सन्तानसौख्यं देहि देहि। बन्धत्वं मृतवत्सत्त्वं च हर हर गर्भरक्षां गुरु गुरु। सकलबाधां कुलजां बाह्यजां कृतमकृतां च नाशय नाशय। सर्वगात्राणि रक्ष रक्ष। गर्भं पोषय पोषय। सर्वोपद्रवं शोषय शोषय स्वाहा। नमो देव्ये महादेव्ये शिवाय सततं नमः। नमः प्रकृते भद्राय नियता प्रणता स्मतां। भगवन् देवदेव शकृपया त्वं जगत्प्रभो। वश्चाख्यं कवचं ब्रूहि मह्यं शिष्यानते नघा। यस्य प्रभावात् देवेश वंशवृद्धिर्हि जायते। सूर्य उवाच। शृणु पुत्र प्रवक्ष्यामि वक्षाख्यं कवचं शुभं। सन्तनावृद्धिपर्षणात् गर्भरक्षा सदा नृणां। वन्ध्यापि लभते पुत्रं काकवन्ध्या सुतैर्यता। मृतावत्सा सुपुत्रा स्यात् गर्भस्थिरप्रजायते। अपुष्पा पुष्पणी यस्य धारणाश्च सुखप्रसुः। कन्यापुत्रारपुत्रिणी स्यास्य देयस्तोत्रप्रभावतः। भूतप्रेतजा बाधा या बाधा कुलदिज्यजा। गृहबाधा देवबाधा बाधा शत्रुकृता च या। भस्मीभवन्ति सर्यास्ता कवचस्य प्रभावतः। सर्वरोगा विनश्यन्ति गर्भबालग्रहाश्च ये। ॐ पूर्वं रक्षतु वाराहि अग्नेयामम्बिका स्वयं। दक्षिणे चण्डिका रक्षेत् नैऋत्यां शववाहिनी। वाराही पश्चिमे रक्षेत् वायव्यां च महेश्वरी। उत्तरे वैष्णवी रक्षेत् ईशाने सिंहवाहिनी। ऊर्ध्वां च शारदा रक्षेत् दधो रक्षतु पार्वती। शाकम्भरी शिरो रक्षेत् मुखं रक्षतु भैरवी। कण्ठं रक्षतु चामुण्डा हृदयं रक्षात् ततः शिवा। ईशानी च भुजो रक्षेत् कुक्षो नाभिं च कालिका। अपर्णा ह्यः पुत्रं रक्षेत् कटिं बस्ति शिवप्रिया। उरु रक्षतु कौमारी जया जानुद्वयं तथा। गुल्फोपादौ सदा रक्षेत् ब्रह्माणि परमेश्वरी। सर्वाङ्गानि रक्षेत् दुर्गा दुर्गा दुर्गार्तिनाशिनी। नमो देव्ये महादेव्ये दुर्गायै सततं नमः। पुत्रसौख्यं देहि देहि गर्भरक्षां कुरुष्वनः। ॐ ह्रीं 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 श्रीं श्रीं ह्रीं ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपायै नवकोटिमूर्तये दुर्गादेव्यै नमः। ह्रीं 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 दुर्गार्तिनाशिनी सन्तानसौख्यं देहि देहि। बन्धत्वं मृतवत्सत्त्वं च हर हर गर्भरक्षां गुरु गुरु। सकलबाधां कुलजां बाध्यजां कृतवकृतां च नाशय नाशय। गर्भगात्राणि रक्ष रक्ष। गर्भं पोषय पोषय। गर्भोपद्रवं शोषय शोषय स्वाहा। अनेन कवचनाङ्गं सप्तवाराभिमन्त्रितं। ऋतुस्नानजलं पीत्वा भवेद् गर्भवती ध्रुवं। गर्भपातभये पीत्वा दृढगर्भा प्रजायते। अनेन कवचेनाथ मर्जिजाता निमेषमा। सर्वबाधा विनिर्मुक्तो गर्भिणी स्यान्नम संशयः। अनेन कवचेन्नेह ग्रन्थितं रक्तदोरकं कटिदेशे धारयन्ति सुपुत्र सुखभागिनी। असूतपुत्रमिन्द्राणां जयन्तं प्रभावतः। गुरुपदिष्टवंशाख्यं कवचं तदितं सुखे। गुह्याद्गुह्यतरं चेदं न प्राकशं हि सर्वतः। धारणात् पठयेदस्य वंशच्छेदो न जायते। बाला विनश्यन्ति पश्यन्ति गर्भस्तात्र बला क्रतश्च जाश्च वन्ध्याः। बलागृहीर्भूतगणेश्च रोगैर्न यत्र धर्माचरणं गृहे स्यात्। धर्माचरणं गृहे स्यात्। ॐ नमः इति। ॐ ह्रीं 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 श्रीं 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 ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपाये नवकोटिमूर्तये दुर्गादेव्यै नमः। ॐ ह्रीं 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 दुर्गार्तिनाशिनी सन्तानसौख्यं देहि देहि। बन्धत्वं मृतवत्सत्त्वं च हर हर गर्भरक्षां गुरु गुरु। सकलबाधां कुलजां बाह्यजां कृतमकृतां च नाशय नाशय। सर्वगात्राणि रक्ष रक्ष। गर्भं पोषय पोषय। सर्वोपद्रवं शोषय शोषय स्वाहा। नमो देव्ये महादेव्ये शिवाय सततं नमः। नमः प्रकृते भद्राय नियता प्रणता स्मतां। भगवन् देवदेव शकृपया त्वं जगत्प्रभो। वश्चाख्यं कवचं ब्रूहि मह्यं शिष्यानते नघा। यस्य प्रभावात् देवेश वंशवृद्धिर्हि जायते। सूर्य उवाच शृणु पुत्र प्रवक्ष्यामि वक्षाख्यं कवचं शुभं। सन्तनावृद्धिपर्षणात् गर्भरक्षा सदा नृणां। वन्ध्यापि लभते पुत्रं काकवन्ध्या सुतैर्यता। मृता वत्सा सुपुत्रा स्यात् गर्भस्थिरप्रजायते। अपुष्पा पुष्पिणी यस्य धारणाश्च सुखप्रसुः। कन्यापुत्रारपुत्रिणी स्यास्य देयस्तोत्रप्रभावतः। भूतप्रेतजा बाधा या बाधा कुलदिज्जया। गृहबाधा देवबाधा बाधा शत्रुकृता च या। भस्मीभवन्ति सर्यास्ता कवचस्य प्रभावतः। सर्वरोगा विनश्यन्ति गर्भबालग्रहाश्च ये। ॐ पूर्वं रक्षतु वाराहि अग्नेयामम्बिका स्वयं। दक्षिणे चण्डिका रक्षेत् नैऋत्यां शववाहिनी। वाराही पश्चिमे रक्षेत् वायव्यां च महेश्वरी। उत्तरे वैष्णवी रक्षेत् ईशाने सिंहवाहिनी। ऊर्ध्वां च शारदा रक्षेत् दधो रक्षतु पार्वती। शाकम्भरी शिरो रक्षेत् मुखं रक्षतु भैरवी। कण्ठं रक्षतु चामुण्डा हृदयं रक्षात् ततः शिवा। ईशानी च भुजो रक्षेत् कुक्षो नाभिं च कालिका। अपर्णाह्यः पुत्रं रक्षेत् कटिं बस्ति शिवप्रिया। उरु रक्षतु कौमारी जया जानुद्वयं तथा। गुल्फोपादौ सदा रक्षेत् ब्रह्माणि परमेश्वरी। सर्वाङ्गानि रक्षेत् दुर्गा दुर्गा दुर्गार्तिनाशिनी। नमो देव्ये महादेव्ये दुर्गायै सततं नमः। पुत्रसौख्यं देहि देहि गर्भरक्षां कुरुष्व नः। ॐ ह्रीं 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 श्रीं श्रीं ह्रीं ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपायै नवकोटिमूर्तये दुर्गादेव्यै नमः। ह्रीं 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 दुर्गार्तिनाशिनी सन्तानसौख्यं देहि देहि बन्धत्वं मृतवत्सत्वं च हर हर गर्भरक्षां गुरु गुरु सकलबाधां कुलजां बाधजां कृतवकृतां च नाश नाशय। गर्भगात्राणि रक्ष रक्ष गर्भं पोषय पोषय गर्भोपद्रवं शोषय शोषय स्वाहा। अनेन कवचनाङ्गं सप्तवाराभिमन्त्रितं ऋतुस्नानजलं पीत्वा भवेद् गर्भवती ध्रुवं। गर्भपातभये पीत्वा दृढगर्भा प्रजायते। अनेन कवचेनाथ मर्जिजाता निमेषमा सर्वबाधा विनिर्मुक्तो गर्भिणी स्यान्नम संशयः। अनेन कवचेन्नेह ग्रन्थितं रक्तदोरकं कटिदेशे धारयन्ति सुपुत्र सुखभागिनी। असूतपुत्रमिन्द्राणां जयन्तं प्रभावतः गुरुपदिष्टवंशाख्यं कवचं तदितं सुखे। गुह्याद्गुह्यतरं चेदं न प्राकशं हि सर्वतः। धारणात् पठयेदस्य वंशच्छेदो न जायते। बाला विनश्यन्ति पश्यन्ति गर्भस्तात्रा बला क्रतश्च जाश्च वन्ध्याः। बलागृहीर्भूतगणेश्च रोगैर्न यत्र धर्माचरणं गृहे स्यात्। धर्माचरणं गृहे स्यात्। ॐ नमः इति। ॐ ह्रीं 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 श्रीं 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 ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपाये नवकोटिमूर्तये दुर्गादेव्यै नमः। ॐ ह्रीं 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 दुर्गार्तिनाशिनी सन्तानसौख्यं देहि देहि बन्धत्वं मृतवत्सत्वं च हर हर गर्भरक्षां गुरु गुरु सकलबाधां कुलजां बाह्यजां कृतमकृतां च नाशय नाशय। सर्वगात्राणि रक्ष रक्ष गर्भं पोषय पोषय सर्वोपद्रवं शोषय शोषय स्वाहा। नमो देव्ये महादेव्ये शिवाय सततं नमः। नमः प्रकृते भद्राय नियता प्रणता स्मतां। भगवन् देवदेव शकृपया त्वं जगत्प्रभो। वश्चाख्यं कवचं ब्रूहि मह्यं शिष्यानते नघा। यस्य प्रभावात् देवेश। वंशवृद्धिर्हि जायते। सूर्य उवाच शृणु पुत्र प्रवक्ष्यामि वक्षाख्यं कवचं शुभं। सन्तानावृद्धिपर्हणात् गर्भरक्षा सदा नृणां। वन्ध्यापि लभते पुत्रं काकवन्ध्या सुतैर्यता। मृता वत्सा सुपुत्रा स्यात् गर्भस्थिरप्रजायते। अपुष्पा पुष्पणी यस्य धारणाश्च सुखप्रसुः। कन्यापुत्रारपुत्रिणी स्यास्यदेयस्तोत्रप्रभावतः। भूतप्रेतजा बाधा या बाधा कुलदैज्यजा। गृहबाधा देवबाधा बाधा शत्रुकृता च या। भस्मीभवन्ति सर्यास्ता कवचस्य प्रभावतः। सर्वरोगा विनश्यन्ति गर्भबालग्रहाश्च ये। ॐ पूर्वं रक्षतु वाराहि अग्नेयामम्बिका स्वयं। दक्षिणे चण्डिका रक्षेत् नैऋत्यां वृषभवाहिनी। वाराही पश्चिमे रक्षेत् वायव्यां च महेश्वरी। उत्तरे वैष्णवी रक्षेत् ईशाने सिंहवाहिनी। ऊर्ध्वां च शारदा रक्षेत् दधो रक्षतु पार्वती। शाकम्भरी शिरो रक्षेत् मुखं रक्षतु भैरवी। कण्ठं रक्षतु चामुण्डा हृदयं रक्षात् ततः शिवा। ईशानी च भुजो रक्षेत् कुक्षो नाभिं च कालिका। अपर्णाह्यः पुत्रं रक्षेत् कटिं बस्ति शिवप्रिया। उरु रक्षतु कौमारी जया जानुद्वयं तथा। गुल्फोपादो सदा रक्षेत् ब्रह्माणि परमेश्वरी। सर्वाङ्गानि रक्षेत् दुर्गा दुर्गा दुर्गार्तिनाशिनी। नमो देव्ये महादेव्ये दुर्गायै सततं नमः। पुत्रसौख्यं देहि देहि गर्भरक्षां कुरुष्व नः। ॐ ह्रीं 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 श्रीं श्रीं ह्रीं ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपायै नवकोटिमूर्तये दुर्गादेव्यै नमः। ह्रीं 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 दुर्गार्तिनाशिनी सन्तानसौख्यं देहि देहि बन्धत्वं मृतवत्सत्वं च हर हर गर्भरक्षां गुरु गुरु सकलबाधां कुलजां बाधजां कृतवकृतां च नाश नाशय। गर्भगात्राणि रक्ष रक्ष गर्भं पोषय पोषय गर्भोपद्रवं शोषय शोषय स्वाहा। अनेन कवचनाङ्गं सप्तवाराभिमन्त्रितं ऋतुस्नानजलं पीत्वा भवेद् गर्भवती ध्रुवं। गर्भपातभये पीत्वा दृढगर्भा प्रजायते। अनेन कवचेनाथ मर्जिजाता निमेषमा सर्वबाधा विनिर्मुक्तो गर्भिणी स्यान्नम संशयः। अनेन कवचेन्नेह ग्रन्थितं रक्तदोरकं कटिदेशे धारयन्ति सुपुत्र सुखभागिनी। असूतपुत्रमिन्द्राणां जयन्तं प्रभावतः गुरुपदिष्टवंशाख्यं कवचं तदिदं सुखे। गुह्याद्गुह्यतरं चेदं न प्राकशं हि सर्वतः। धारणात् पठयेदस्य वंशच्छेदो न जायते। बाला विनश्यन्ति पश्यन्ति गर्भस्तात्र बला कृतश्च जाश्च वन्ध्याः। बलागृहीर्भूतगणेश्च रोगैर्न यत्र धर्माचरणं गृहे स्यात्। धर्माचरणं गृहे स्यात्। ॐ नमः इति। ॐ ह्रीं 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 श्रीं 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 ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपाये नवकोटिमूर्तये दुर्गादेव्यै नमः। ॐ ह्रीं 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 दुर्गार्तिनाशिनी सन्तानसौख्यं देहि देहि बन्धत्वं मृतवत्सत्वं च हर हर गर्भरक्षां गुरु गुरु सकलबाधां कुलजां बाह्यजां कृतमकृतां च नाशय नाशय। सर्वगात्राणि रक्ष रक्ष गर्भं पोषय पोषय सर्वोपद्रवं शोषय शोषय स्वाहा। नमो देव्ये महादेव्ये शिवाय सततं नमः। नमः प्रकृते भद्राय नियता प्रणता स्मतां। भगवन् देवदेव शकृपया त्वं जगत्प्रभो। वश्चाख्यं कवचं ब्रूहि मह्यं शिष्यानते नघा। यस्य प्रभावात् देवेश वंशवृद्धिर्हि जायते। सूर्य उवाच शृणु पुत्र प्रवक्ष्यामि वक्षाख्यं कवचं शुभं। सन्तानावृद्धिपर्हणात् गर्भरक्षा सदा नृणां। वन्ध्यापि लभते पुत्रं काकवन्ध्या सुतैर्यता। मृता वत्सा सुपुत्रा स्यात् गर्भस्थिरप्रजायते। अपुष्पा पुष्पणी यस्य धारणाश्च सुखप्रसुः। कन्यापुत्रारपुत्रेणी स्यास्य देयस्तोत्रप्रभावतः। भूतप्रेतजा बाधा या बाधा कुलदैज्यजा गृहबाधा देवबाधा बाधा शत्रुकृता च या। भस्मीभवन्ति सर्यास्ता कवचस्य प्रभावतः। सर्वरोगा विनश्यन्ति गर्भबालग्रहाश्च ये। ॐ पूर्वं रक्षतु वाराहि अग्नेयामम्बिका स्वयं। दक्षिणे चण्डिका रक्षेत् नैऋत्यां वृषभवाहिनी। वाराही पश्चिमे रक्षेत् वायव्यां च महेश्वरी। उत्तरे वैष्णवी रक्षेत् ईशाने सिंहवाहिनी। ऊर्ध्वां च शारदा रक्षेत् दधो रक्षतु पार्वती। शाकम्भरी शिरो रक्षेत् मुखं रक्षतु भैरवी। कण्ठं रक्षतु चामुण्डा हृदयं रक्षात् ततः शिवा। ईशानी च भुजो रक्षेत् कुक्षो नाभिं च कालिका। अपर्णाह्यः पुत्रं रक्षेत् कटिं बस्ति शिवप्रिया। उरु रक्षतु कौमारी जया जानुद्वयं तथा। गुल्फो पादो सदा रक्षेत् ब्रह्माणि परमेश्वरी। सर्वाङ्गानि रक्षेत् दुर्गा दुर्गा दुर्गार्तिनाशिनी। नमो देव्ये महादेव्ये दुर्गायै सततं नमः। पुत्रसौख्यं देहि देहि गर्भरक्षां कुरुष्व नः। ॐ ह्रीं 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 श्रीं श्रीं ह्रीं ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपायै नवकोटिमूर्तये दुर्गादेव्यै नमः। ह्रीं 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 दुर्गार्तिनाशिनी सन्तानसौख्यं देहि देहि बन्धत्वं मृतवत्सत्वं च हर हर गर्भरक्षां गुरु गुरु सकलबाधां कुलजां बाध्यजां कृतवकृतां च नाश नाशय। गर्भगात्राणि रक्ष रक्ष गर्भं पोषय पोषय गर्भोपद्रवं शोषय शोषय स्वाहा। अनेन कवचनाङ्गं सप्तवाराभिमन्त्रितं ऋतुस्नानजलं पीत्वा भवेद् गर्भवती ध्रुवं। गर्भपातभये पीत्वा दृढगर्भा प्रजायते। अनेन कवचेनाथ मर्जिजाता निमेषमा सर्वबाधा विनिर्मुक्तो गर्भिणी स्यान्नं संशयः। अनेन कवचेन्नेह ग्रन्थितं रक्तदोरकं कटिदेशे धारयन्ति सुपुत्र सुखभागिनी। असूतपुत्रमिन्द्राणां जयन्तं प्रभावतः। गुरुपदिष्टवंशाख्यं कवचं तदिदं सुखे गुह्याद्गुह्यतरं चेदं न प्राकशं हि सर्वतः। धारणात् पठयेदस्य वंशच्छेदो न जायते। बाला विनश्यन्ति पश्यन्ति गर्भस्तात्र बला कृतश्च जाश्च वन्ध्याः। बलागृहीर्भूतगणेश्च रोगैर्न यत्र धर्माचरणं गृहे स्यात्। धर्माचरणं गृहे स्यात्। ॐ नमः इति। ॐ ह्रीं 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 श्रीं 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 ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपाये नवकोटिमूर्तये दुर्गादेव्यै नमः। ॐ ह्रीं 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 दुर्गार्तिनाशिनी सन्तानसौख्यं देहि देहि बन्धत्वं मृतवत्सत्वं च हर हर गर्भरक्षां गुरु गुरु सकलबाधां कुलजां बाह्यजां कृतमकृतां च नाशय नाशय। सर्वगात्राणि रक्ष रक्ष गर्भं पोषय पोषय सर्वोपद्रवं शोषय शोषय स्वाहा। नमो देव्ये महादेव्ये शिवाय सततं नमः। नमः प्रकृते भद्राय नियता प्रणता स्मतां। भगवन् देवदेव शकृपया त्वं जगत्प्रभो। वश्चाख्यं कवचं ब्रूहि मह्यं शिष्यानते नघा। यस्य प्रभावात् देवेश वंशवृद्धिर्हि जायते। सूर्य उवाच शृणु पुत्र प्रवक्ष्यामि वक्षाख्यं कवचं शुभं। सन्तनावृद्धिपर्हणात् गर्भरक्षा सदा नृणां। वन्ध्यापि लभते पुत्रं काकवन्ध्या सुतैर्यता। मृता वत्सा सुपुत्रा स्यात् गर्भस्थिरप्रजायते। अपुष्पा पुष्पणी यस्य धारणाश्च सुखप्रसुः। कन्यापुत्रारपुत्रेणी स्यास्य देयस्तोत्रप्रभावतः। भूतप्रेतजा बाधा या बाधा कुलदैज्यजा गृहबाधा देवबाधा बाधा शत्रुकृता च या। भस्मीभवन्ति सर्यास्ता कवचस्य प्रभावतः। सर्वरोगा विनश्यन्ति। गर्भबालग्रहाश्च ये। ॐ पूर्वं रक्षतु वाराहि अग्नेयामम्बिका स्वयं दक्षिणे चण्डिका रक्षेत् नैऋत्यां वृषभवाहिनी वाराही पश्चिमे रक्षेत् वायव्यां च महेश्वरी उत्तरे वैष्णवी रक्षेत् ईशाने सिंहवाहिनी ऊर्ध्वां च शारदा रक्षेत् दधो रक्षतु पार्वती शाकम्भरी शिरो रक्षेत् मुखं रक्षतु भैरवी कण्ठं रक्षतु चामुण्डा हृदयं रक्षात् ततः शिवा ईशानी च भुजो रक्षेत् कुक्षो नाभिं च कालिका अपर्णा ह्यः पुत्रं रक्षेत् कटिं बस्ति शिवप्रिया उरु रक्षतु कौमारी जया जानुद्वयं तथा गुल्फो पादो सदा रक्षेत् ब्रह्माणि परमेश्वरी सर्वाङ्गानि रक्षेत् दुर्गा दुर्गा दुर्गार्तिनाशिनी। नमो देव्ये महादेव्ये दुर्गायै सततं नमः। पुत्रसौख्यं देहि देहि गर्भरक्षां कुरुष्व नः। ॐ ह्रीं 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 श्रीं श्रीं ह्रीं ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपायै नवकोटिमूर्तये दुर्गादेव्यै नमः। ह्रीं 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 दुर्गार्तिनाशिनी सन्तानसौख्यं देहि देहि बन्धत्वं मृतवत्सत्वं च हर हर गर्भरक्षां गुरु गुरु सकलबाधां कुलजां बाध्यजां कृतवकृतां च नाश नाशय गर्भगात्राणि रक्ष रक्ष गर्भं पोषय पोषय गर्भोपद्रवं शोषय शोषय स्वाहा। अनेन कवचनाङ्गं सप्तवाराभिमन्त्रितं ऋतुस्नानजलं पीत्वा भवेद् गर्भवती ध्रुवं गर्भपातभये पीत्वा दृढगर्भा प्रजायते। अनेन कवचेनाथ मर्जिजाता निमेषमा सर्वबाधा विनिर्मुक्तो गर्भिणी स्यान्नम संशयः। अनेन कवचेन्नेह ग्रन्थितं रक्तदोरकं कटिदेशे धारयन्ति सुपुत्र सुखभागिनी असूतपुत्रमिन्द्राणां जयन्तं प्रभावतः गुरुपदिष्टवंशाख्यं कवचं तदिदं सुखे गुह्याद्गुह्यतरं चेदं न प्राकशं हि सर्वतः। धारणात् पठयेदस्य वंशच्छेदो न जायते बाला विनश्यन्ति पश्यन्ति गर्भस्तात्र बला कृतश्च जाश्च बन्ध्याः बलागृहीर्भूतगणेश्च रोगैर्न यत्र धर्माचरणं गृहे स्यात् धर्माचरणं गृहे स्यात्। ॐ नमः इति। ॐ ह्रीं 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 श्रीं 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 ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपाये नवकोटिमूर्तये दुर्गादेव्यै नमः। ॐ ह्रीं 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 दुर्गार्तिनाशिनी सन्तानसौख्यं देहि देहि बन्धत्वं मृतवत्सत्वं च हर हर गर्भरक्षां गुरु गुरु सकलबाधां कुलजां बाह्यजां कृतमकृतां च नाशय नाशय सर्वगात्राणि रक्ष रक्ष गर्भं पोषय पोषय सर्वोपद्रवं शोषय शोषय स्वाहा। नमो देव्ये महादेव्ये शिवाय सततं नमः। नमः प्रकृते भद्राय नियता प्रणता स्मतां भगवन् देवदेव शकृपया त्वं जगत्प्रभो वश्चाख्यं कवचं ब्रूहि मह्यं शिष्यानते नघा यस्य प्रभावात् देवेश वंशवृद्धिर्हि जायते। सूर्य उवाच शृणु पुत्र प्रवक्ष्यामि वक्षाख्यं कवचं शुभं सन्तनावृद्धिपर्हणात् गर्भरक्षा सदा नृणां वन्ध्यापि लभते पुत्रं काकवन्ध्या सुतैर्यता मृता वत्सा सुपुत्रा स्यात् गर्भस्थिरप्रजायते अपुष्पा पुष्पणी यस्य धारणाश्च सुखप्रसुः कन्यापुत्रारपुत्रेणी स्यासदेयस्तोत्रप्रभावतः भूतप्रेततजा बाधा या बाधा कुलदैज्यजा गृहबाधा देवबाधा बाधा शत्रुकृता च या भस्मीभवन्ति सर्यास्ता कवचस्य प्रभावतः सर्वरोगा विनश्यन्ति गर्भबालग्रहाश्च ये। ॐ पूर्वं रक्षतु वाराहि अग्नेयामम्बिका स्वयं दक्षिणे चण्डिका रक्षेत् नैऋत्यां वृषभवाहिनी वाराही पश्चिमे रक्षेत् वायव्यां च महेश्वरी उत्तरे वैष्णवी रक्षेत् ईशाने सिंहवाहिनी ऊर्ध्वां च शारदा रक्षेत्। दधो रक्षतु पार्वती। शाकम्भरी शिरो रक्षेत् मुखं रक्षतु भैरवी। कण्ठं रक्षतु चामुण्डा हृदयं रक्षात् ततः शिवा। ईशानी च भुजो रक्षेत् कुक्षो नाभिं च कालिका। अपर्णाह्यः पुत्रं रक्षेत् कटिं बस्ति शिवप्रिया। उरु रक्षतु कौमारी जया जानुद्वयं तथा। गुल्फो पादो सदा रक्षेत् ब्रह्माणि परमेश्वरी। सर्वाङ्गानि रक्षेत् दुर्गा दुर्गा दुर्गार्तिनाशिनी। नमो देव्ये महादेव्ये दुर्गायै सततं नमः। पुत्रसौख्यं देहि देहि गर्भरक्षां कुरुष्व नः। ॐ ह्रीं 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 श्रीं श्रीं ह्रीं ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपायै नवकोटिमूर्तये दुर्गादेव्यै नमः। ह्रीं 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 दुर्गार्तिनाशिनी सन्तानसौख्यं देहि देहि बन्धत्वं मृतवत्सत्वं च हर हर गर्भरक्षां गुरु गुरु सकलबाधां कुलजां बाध्यजां कृतवकृतां च नाश नाशय। गर्भगात्राणि रक्ष रक्ष गर्भं पोषय पोषय गर्भोपद्रवं शोषय शोषय स्वाहा। अनेन कवचनाङ्गं सप्तवाराभिमन्त्रितं ऋतुस्नानजलं पीत्वा भवेद् गर्भवती ध्रुवं। गर्भपातभये पीत्वा दृढगर्भा प्रजायते। अनेन कवचेनाथ मर्जिजाता निमेषमा सर्वबाधा विनिर्मुक्तो गर्भिणी स्यान्ननं संशयः। अनेन कवचेन्नेह ग्रन्थितं रक्तदोरकं कटिदेशे धारयन्ति सुपुत्रा सुखभागिनी। असूतपुत्रमिन्द्राणां जयन्तं प्रभावतः गुरुपदिष्टवंशाख्यं कवचं तदिदं सुखे। गुह्याद्गुह्यतरं चेदं न प्राकशं हि सर्वतः। धारणात् पठयेदस्य वंशच्छेदो न जायते। बाला विनश्यन्ति पश्यन्ति गर्भस्तात्रा बला क्रतश्च जाश्च बन्ध्याः। बलागृहीर्भूतगणेश्च रोगैर्न यत्र धर्माचरणं गृहे स्यात्। धर्माचरणं गृहे स्यात्। ॐ नमः इति।